श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं एकषष्टितमः सर्गः। निशाकरमुनिं प्रति स्वपक्षादाहकरणं पक्षादाहकरणं विस्तरेण कथयन् सम्पाति गिरिशिखारात् पतनेन पक्षबलविहीनमपि जराजर्जरितमिदं कलेवरं मुञ्चामीति प्रतिजानीते। ततस्तद्दारुणं कर्म दुष्करं सहसा कृतम् आचचक्षे मुने सर्वं सूर्योनुगमनं तथा भगवन् व्रणयुक्तत्वाल्लज्जया चाकुलेन्द्रियः परिश्रान्तो न शक्नोमि वचनं परिभाषितुम्। अहं चैव जटायुश्च संघर्षात् गर्वमोहितौ आकाशं पतितौ दूरा जिज्ञासन्तौ पराक्रमं कैलासशिखरे भद्वा मुनीनामग्रतः पनं रविस्यादनुयातव्यो यावदस्तं महागिरिम् अप्यावां युगपत्पा प्राप्ताव वपश्याव महीतले रथचक्रप्रमाणानि नगराणि पृथक् पृथक् क्वचिद्वादित्रघोषश्च क्वचिद्भूषणानि स्वनः गायन्ति गायन्ती स्मांगनाह्वह्नीः पश्यावो रक्तवाससः तूर्णमुत्पत्य चाकाशामादित्यपदमास्थितौ आवामालोकया वस्तद्वनं शाद्वलसंस्थितम् उपलैरिव सञ्छन्ना दृश्यते शिलोच्छयैः आपगाभिश्च संवीता सूत्रैरिव वसुन्धरा हिमवान् शैव विन्द्यश्च मेरुश्च सुमहागिरिः भूतले सम्प्रकाशन्ते नागा इव जलाशये तीव्रस्वेदश्च खेदश्च भयं चासीत् तदा वयोः समाविशत मोहश्च ततो मूर्छान मूर्छा च दारुणा न च दिज्ञायते याम्यान्न न चाग्नेयीन वारुणी युगान्ते नियतो लोके लोको हतो दग्ध इवाग्निनां मनश्च मे हतं भूयश्चक्षुः प्राप्यतु संशयं यत्नेन महता हस्मिन् मनसन्धाय चक्षुषी यत्नेन महता भूयो भास्करः प्रतिलोकितः तुल्यपृथ्वी प्रमाणेन भास्करः प्रतिभातिनौ जटायुर्मामना पृच्छ्य निपपातमहीततः तं दृष्ट्वा तूर्णमाकाशादात्मानं मुक्तवानहं पक्षाभ्यां च मया सुप्तो जटायर्न प्रदह्यत प्रमादा तत्र निर्दग्धः पतन् वायुपतादहम् आशंके तं निपतितं जनस्थानजटायुषम् अहं तु पतितो विन्द्ये दग्धपक्षो जडीकृतः राजा च हीनो भ्रात्रा च ये पक्षाभ्यां विक्रमेण च सर्वता मर्तुमेवेच्छन् पतिश्चे शिखराद्गिरेः। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे एकषष्टितमः सर्गः।